श्री गुरुचरणारविन्दाभ्यां नमो नमः। श्री रामचंद्र परब्रह्मणे नमो नमः। विश्वेश्वरं साम्बं मूर्तिं प्रणिपत्य गिराम्बरं टीकां शिशिहितां पूर्वे तर्कसङ्ग्रहः मया अद्य किञ्चित् स्वारसं तत् प्रामाण्यविषये केनचित् महात्मना स्वामी वेदार्थानन्दस्वामिना लिखितं दृष्टम् आसीत्। तत् सर्वेषाम् अग्रे किञ्चित् प्रसिद्धिं कर्तुम् इच्छामि। मानादीनां मेयसिद्धिः इति शास्त्रप्रसिद्धः न्यायः। प्रमाणैरेव सर्वेषां प्रमेयाणां ज्ञानं ज्ञायते। प्रमेयम् अधिजातं यज्ञानं तत् तात्विकं। तात्विकं वा न वा इति निर्णयः कथं भवति इत्युक्ते तात्विकस्यैव ज्ञानस्य श्रेयस्करं। तात्विकज्ञानमेव यथार्थज्ञानम् अथवा प्रमा इत्यपि अभिधीयते। एवञ्च प्रमायाः प्रमात्वनिश्चयः कथं कार्यं भवति कथं भवति इति विचारविषयः शास्त्रकाराणां मुख्यविषयः आसीत्। उत्पन्नायाः प्रमायाः प्रमात्वनिश्चये जाते येन कारणेन सा प्रमा समुत्पन्ना तत् कारणं प्रमाणम् इत्यपि निश्चयते। प्रमाणादुत्पन्नं ज्ञानं प्रमास्यात्। एवञ्च प्रमाणादुत्पन्नत्वम् अथवा प्रामाणिकत्वं यत्र वर्तते तत्रैव प्रमात्वमपि वर्तते इति अतः इति ज्ञाने क्रियमाणः प्रमात्वविचारः प्रामाण्यविचारः इत्यपि वक्तुं शक्यते। अत एव ज्ञानस्य प्रमात्वविषये दार्शनिकानां यो वादः सः प्रामाण्यवादः इत्यपि प्रसिद्धः अस्ति। ज्ञानस्य प्रमात्वचिन्ता अप्रमात्वचिन्ता सहचरी भवति। एतस्मात् हेतोः प्रामाण्यवादे ज्ञानस्य प्रामाण्यम् अप्रामाण्यं च कथमिति विचार्यते परीक्षितम्। स एव विचारः अत्र सांख्य नैयायिक बौद्ध मीमांसक पक्षदर्शनपूर्वकम् अत्र उच्यते। प्रामाण्यं नाम ज्ञानस्य अर्धपरिच्छेदसामर्थ्यम् इति। एवञ्च तद् असामर्थ्यमेव अप्रामाण्यमिति अर्थः भवति। तत् प्रामाण्य अप्रामाण्ययोः ज्ञानधर्मतया एव उत्पत्तिः भवति, ग्रहणं च ज्ञप्तिः च भवति। अनयोश्च ज्ञानगतयोः प्रामाण्य अप्रामाण्ययोः उत्पत्तिः ज्ञप्तिश्च तत्तत् शास्त्रानुसारेण स्वतः वा परतः वा भवति। ज्ञानस्य या उत्पादकसामग्री तयैव यदि ज्ञाने प्रामाण्यमपि गृह्यते चेत् प्रामाण्यस्य उत्पत्तौ स्वतस्त्वम् इत्युच्यते। ज्ञानस्य या ग्राहकसामग्री तयैव सामग्र्या यदि ज्ञानगतं प्रामाण्यं गृह्येत प्रामाण्यस्य ज्ञप्तौ स्वतस्त्वम् इत्युच्यते। एवमेव ज्ञानोत्पादकसामग्री भिन्नसामग्र्या यदि ज्ञानगतप्रामाण्यम् उत्पद्यते तर्हि प्रामाण्यस्य उत्पत्तौ परतस्त्वम् इति उच्यते। ज्ञानग्राहकसामग्री भिन्नसामग्र्या यदि ज्ञानगतप्रामाण्यं गृह्यते ज्ञायते चेत् प्रामाण्यस्य ज्ञप्तौ परतस्त्वम् इति उच्यते। अप्रामाण्यस्य विषयेपि एवमेव स्वीकर्तुं शक्यते। विद्यारण्यस्वामिनः आहुः प्रमाणत्वे स्वतः सांख्याः समाश्रिताः, नैयायिकास्ते परतः, सौगताश्चरमं स्वतः, प्रथमं परतः प्राहुः प्रामाण्यं वेदवादिनः, प्रमाणत्वं स्वतः प्राहुः परतश्च अप्रमाण्यता इति श्लोकं लिखितमासीत् विद्यारण्यस्वामिनः। तदा किं भवति, प्रामाण्यस्य उत्पत्तौ परतस्त्वं केन गृह्यते? बौद्धमते गृह्यते, जैनमते गृह्यते, न्यायवैशेषिकमते गृह्यते। तदैव ज्ञप्तौ परतस्त्वं कुत्र गृह्यते? बौद्धमते गृह्यते, पुनः जैनमते गृह्यते, अनभ्यस्तस्थले गृह्यते जैनमते, तदैव न्यायवैशेषिकमते गृह्यते। स्वतस्त्वम् उत्पत्तौ कुत्र प्रामाण्यस्य उत्पत्तौ स्वतस्त्वं कुत्र कुत्र गृह्यते? सांख्यमते गृह्यते, तदैव मीमांसकमते गृह्यते,
वेदान्तमित्यस्य तदैव ज्ञप्तो स्वतस्थं कुत्र गृह्यते ज्ञप्तो स्वतस्थं गृह्यते अभ्यस्तस्थले जैनमते गृह्यते सांख्यमते गृह्यते मीमांसकमते गृह्यते अथ च वेदान्तमते तदैव अप्रामाण्यस्य यदि पश्यामः अप्रामाण्यस्य उत्पत्तौ स्वतस्त्वं बौद्धमते गृह्यते सांख्यमते गृह्यते परतस्त्वं कुत्र गृह्यते जैनमते गृह्यते तदा न्यायवैशेषिकमते गृह्यते मीमांसकमते गृह्यते वेदान्तमते च गृह्यते कुत्र अप्रामाण्यस्य उत्पत्ति अप्रामाण्यस्य ज्ञप्तौ स्वतस्त्वं कैः गृह्यते चेत् जैनमते गृह्यते सांख्यमते गृह्यते अप्रामाण्यस्य ज्ञप्तौ परतस्त्वं कैः गृह्यते चेत् बौद्धमते गृह्यते जैनमते अनभ्यस्तस्थले गृह्यते न्यायवैशेषिकमते गृह्यते मीमांसामते गृह्यते वेदान्तमते सांख्यानां प्रामाण्यवादः एवं वर्तते सांख्याः प्रामाण्य अप्रामाण्ययोः द्वयोरपि उत्पत्तौ ज्ञप्तौ च स्वतस्थमेव मन्यन्ते सत्कार्यवादिनः खलु सांख्याः यस्मिन् कारणे यदुत्पद्यते कार्यं तत्रैव कारणे पूर्वम् अनभिव्यक्तं सद् विद्यमानम् एव उत्पद्यते इति मतं सांख्यानाम् अस्माभिः दृष्टमेव सांख्यानाम् अतः सत्कार्यवादिनः भवति इति उक्तं तेषां कार्यं कारणे एव निक्षिप्तं भवति तदा तदा कार्यम् उत्पद्यते इति अस्माभिः दृष्टमेव आसीत् इममेव ते अक्षरशः अनुसरन्तः किं कृत्वा सत्कार वादाख्यं सिद्धान्तं सांख्याः ज्ञाने समुत्पाद्यमानस्य प्रामाण्यस्यापि अप्रामाण्यस्य स्वोत्पत्तेः पूर्वं तत्रैव ज्ञाने अनभिव्यक्ततया सत्त्वं मन्यमानाः तस्य उत्पत्तौ ज्ञप्तौ च यथा योग्यं ज्ञान उत्पादक ग्राह सामग्री वर्जं न अन्यत् साधनम् अंगीकुर्वन्ति तथा च सत्कार्यवादिनो हि सर्वमेव कार्यजातं सदुत्पद्यत इति मन्यमानाः प्रामाण्य अप्रामाण्यात्मकत्वे द्वयं स्वतः एव उच्यते न्यायवैशेषिकमते प्रामाण्यवादः कथम् इत्युक्ते नैयायिकास्तु परतः अनुमानादिना ज्ञानस्य प्रामाण्यं ग्राह्यम् उत्पाद्यं चेति वदन्ति अत्र अयम् अर्थः भवति द्वितीय अनव्यवसायेन प्रामाण्यं गृह्यते तदा हि प्रथम अयं घटः इति ज्ञानं भवति ततः ज्ञानज्ञानत्वे इति निर्विकल्पं भवति ततः घटमहं जानामि इति अनुव्यवसायः भवति ततः व्यवसायः नष्टत्वात् पुनः घटोऽयमिति व्यवसायः भवति ततस्य घटमहं जानामि इति अनुव्यवसायः भवति तेन प्रामाण्यं गृह्यते नैयायिकाः परतः प्रामाण्यवादिनः ज्ञानगतं प्रामाण्यं च अप्रामाण्यं च परतः एव उत्पद्यते प्रामाण्यं भवतु अप्रामाण्यं भवतु परतः एव उत्पद्यते तदेव ज्ञायते इति तेषां मतं ज्ञानस्य या उत्पादकसामग्री ततो भिन्नया सामग्र्या एव ज्ञाने प्रामाण्यम् उत्पद्यते ज्ञानस्य या ग्राहकसामग्री ततः भिन्नया सामग्र्या ज्ञानगतं तत् प्रामाण्यं गृह्यते इति नैयायिकाः मन्यन्ते एवमेव ज्ञाने अप्रामाण्यमपि ज्ञानोत्पादकसामग्री भिन्नसामग्र्या उत्पद्यते ज्ञानग्राहकसामग्री भिन्नसामग्र्या गृह्यते च तेषां न्यायमते ज्ञानोत्पादकसामग्री विषयेन्द्रियसन्निकर्षादिकं भवति ज्ञानग्राहकसामग्री भवति प्रत्यक्षप्रमाणं तच्च अनुव्यवसायात्मकं मानसं प्रत्यक्षं भवति ज्ञाने प्रामाण्य उत्पादकसामग्री तु गुणः ज्ञानगतप्रामाण्यग्राहकसामग्री च अनुमानप्रमाणं तच्च सफलप्रवृत्तिजनक हेतुकम् अनुमानं स्वीक्रियते एवमेव ज्ञाने अप्रामाण्य उत्पादकसामग्री भवति दोषः अप्रामाण्यग्राहक सामग्री तु अनुमानप्रमाणमेव तच्च निष्फलवृत्तिजनक हेतुत्वकम् अनुमानं भवति
तथा च उक्तं न्यायवैशेषिकवादिनः प्रामाण्यवादं विशदतया एवं वदन्ति सर्वं खल्वपि कारणादीनात्मलाभं कार्यं तत्कारणगुणदोषाभ्यां शुद्धम् अशुद्धं च भवति। स्वतः प्रामाण्यं नैयायिकाः न अङ्गीकुर्वन्ति। स्वतः एव ज्ञानस्य प्रामाण्ये इदं ज्ञानं प्रमा वा न वा इत्याकारस्य ज्ञानगतप्रमाणसंशयस्य तत्र असम्भवः भवति। तदुक्तं तर्कसङ्ग्रहदीपिकायाम् अन्नं भट्टेन स्वतः प्रामाण्यग्रहे जलज्ञां प्रमा न वा इत्यनभ्यासदशायां प्रमात्वसंशयः न भवति। अनिव्यवसायेन प्रामाण्यस्य निश्चितत्वात् तस्मात् स्वतो ग्राह्यत्वाभावात् परतो ग्राह्यत्वमेव इति नैयायिकानां वादः। बौद्धानां प्रामाण्यवादः कथं भवति? बौद्धस्य ज्ञानानां स्वाभाविकम् अप्रमाणत्वं परापेक्षश्च प्रामाण्यम्। अतः तेषां मते किं भवति? गुणाभावः एव दोषः इत्युच्यन्ते इति बौद्धानां मतं। गुणैः प्रामाण्यं ज्ञानस्य भवति। ज्ञानस्य प्रामाण्यं प्रति गुणाः कारणं भवन्ति। कारणाभावे सति तत् कार्यं न जन्यते इति असति गुणे ज्ञानस्य अप्रामाण्यम्। तच्च अप्रामाण्यं गुणाभावभूतेन दोषेण ततश्च गुणाभावरक्षितं स्वाभाविकम् अप्रामाण्यं ज्ञानस्य पर्यवसितम्। एवञ्च गुणाधीनं ज्ञानस्य प्रामाण्यं गुणाभाव उपलक्षितं स्वाभाविकञ्च अप्रामाण्यम् इति बौद्ध मतं सिद्धम्। मीमांसकानां सिद्धान्तः। मीमांसकानां सिद्धान्तः सर्वेषां मीमांसकानां सिद्धान्तः अस्माभिः पठितमेव अस्ति। स्वतो ग्राह्यत्वेन ते अङ्गीकुर्वन्ति। यद्यपि तेषां मते भेदाः अस्ति इति अस्माकं पठितव्यः। गुरवः वदन्ति तत्र स्वतो ग्राह्यत्वं वर्तते, किन्तु व्यवसायात्मकं ज्ञानमेव समूहारम्भज्ञानमेव आदौ उत्पत्तिः भवति। यदा मुरारी मिश्राणां मते किं भवन्ति? अनुव्यवसायिकज्ञानमेव भवति इति उच्यन्ते। तदा भाटानां मते तु ज्ञाततालिङ्गक अनुमानमेव भवति इति। त्रयाणामपि मीमांसकानाम् एतद् भेदाः सन्ति, किन्तु स्वतो ग्राह्यत्वमेव प्रामाण्यस्य ते सर्वेपि अङ्गीकुर्वन्ति इति अस्माभिः पठितमेव अस्ति। प्रामाण्यं स्वतः एव। भट्टगुरुमिश्राणां त्रयाणां मीमांसकानां तत्तत् मतभेदे स्थितेपि सर्वेपि ते स्वतः प्रामाण्यवादिनः एव। ज्ञानस्य या उत्पादकसामग्री सैव ज्ञानगतस्य प्रामाण्यस्यापि उत्पादकसामग्री, किञ्च ज्ञानस्य या ग्राहकसामग्री सैव ज्ञानगतस्य प्रामाण्यस्यापि ग्राहिका इति त्रयेपि मीमांसकाः वदन्ति। यथा यया सामग्र्या घटज्ञानं जन्यते तया घटज्ञानगतं प्रामाण्यमपि जन्यते, यया च सामग्र्या घटज्ञानं गृह्यते तया घटज्ञानगतं प्रामाण्यमपि गृह्यते। अतएव प्रामाण्यं स्वतः एव उत्पद्यते ज्ञायते च इति मीमांसकानां वादः। ज्ञानग्राहकसामग्र्याः तस्याः स्वरूपं तु प्रतिमीमांसकसम्प्रदायं भिन्नम् अस्ति इति अस्माकं चिन्तितमेव अस्ति। भाट्टमते ज्ञाततालिङ्गक अनुमानमेव ज्ञानग्राहकसामग्री भवति। गुरुमते तु ज्ञानं स्वयमेव स्वस्य ग्राहकसामग्री भवति। मुरारिमिश्रमते तु अनिव्यवसायः अस्ति ज्ञानग्राहकसामग्री। स्वतः सर्वप्रमाणानां प्रामाण्यमिति गम्यतां न हि स्वतोऽसती शक्तिः कर्तुमन्येन शक्यते इति श्लोकः वर्तते। श्रीमद्कुमारिलभट्टानां मते ज्ञाने अन्यनिरपेक्षमेव प्रामाण्यं वर्तते। एवं हि प्रामाण्यस्य उत्पत्तौ स्वतस्थं सिद्ध्यति, तस्य ज्ञप्तौ स्वतस्थं तु एवं भवति। ज्ञानम् अतीन्द्रियमिति भाट्टमतं अतीन्द्रियमिति एव उच्यते। तच्च ज्ञानम् उत्पन्नं सत् स्वस्य विषये ज्ञाततारूपं कमपि धर्मं जनयति। इयन्ते विषयगता ज्ञातता प्रत्यक्षेण गृह्यते। घटमहं जानामि। अनया च प्रत्यक्षीकृतेन विषयगतया ज्ञाततया घटादिविषयकं ज्ञानम् अनुमीयते।
यदा अहं घटविषयकज्ञानवान् तदाविध ज्ञाततावत्वात् इति अनुमानरूपेण अत्र ज्ञाततारूपहेतुना अतीन्द्रियस्य ज्ञानस्य अनुमानकाले तज्ज्ञानगतं प्रमात्वम् अथवा प्रामाण्यमपि स्वयमेव ज्ञायते इत्यतः प्रामाण्यस्य ज्ञप्तावपि स्वतस्थं तत्र सिद्धं भवति। प्राभाकराणां मते ज्ञानं स्वग्राह्यं भवति। ज्ञानं ज्ञातृज्ञानज्ञेयानि कुर्वन्ति इति तेनैव समुत्पद्यन्ते इति। मितिः माता नेयम् इति त्रिपुटितं वर्तते खलु तेषाम्। अस्य मते व्यवसायात्मकमेव सर्वं ज्ञानं भवति। तथा हि अयं घटः घटमहं जानामि इत्यादिभिः व्यवहारैः स्वज्ञेयं स्वज्ञातारश्च ज्ञानं विषयीकरोति। एवञ्च ज्ञानेन प्रमैव विषयीक्रियते इति प्रमा स्वयमेव प्रमात्वस्य प्रकाशिका सिद्धा भवति। अतः प्रमात्वस्य अथवा प्रामाण्यस्य ज्ञप्तो स्वतस्त्रमपि अत्र सिद्धं भवति प्राभाकरमिति। मुरारिमिश्रमते अतीन्द्रियस्य ज्ञानस्य प्रथम अनुव्यवसायेनैव ग्रहणं भवति। अनुव्यवसायेन ज्ञानस्य ग्रहणकाले तेन सहैव प्रामाण्यरूप ज्ञानगतप्रकारता अपि गृह्यते इति ज्ञानं तद्गतप्रामाण्यं च उभयमपि एकेनैव अनुव्यवसायेन ज्ञाने अनुव्यवसायेन प्रकाशमाने सति तद्गतं प्रामाण्यमपि प्रकाशते इति प्रामाण्यं न पृथक् प्रकाशम् अपेक्षते। प्रामाण्यं यदा दीपः ज्योतिः प्रकाशार्थम् अन्यत् यदा नापेक्षते तदा ज्ञानमपि स्वस्य प्रकाशं स्वयमेव करोति, अन्यत् नापेक्षते। एवञ्च प्रामाण्यस्य ज्ञात्वा स्वतस्थं सिद्धं भवति। एवञ्च सर्वेषां तु मीमांसकानां मध्ये तत्त्वज्ञानविषयकज्ञानेन तत्त्वज्ञानप्रामाण्यं गृह्यते। इदमेव प्रामाण्यस्य ज्ञात्वा स्वतस्थम् इति मीमांसकाः वदन्ति। अप्रामाण्यं तु परतः ज्ञानगतम् अप्रामाण्यं तु परत एव उत्पद्यते ज्ञायते इति प्राभाकरेभ्यः अन्यत्र मीमांसकानां मध्ये वर्तते। तत् प्राभाकरास्तु सर्वं ज्ञानं परमात्मकम् इति वदन्तः अप्रामाण्यं क्वचिदपि ज्ञाने नोत्पद्यते न वा गृह्यते इति तेषां मतं। ज्ञानोत्पादकसामग्री भिन्नसामग्र्या एव ज्ञाने अप्रामाण्यम् उत्पद्यते गृह्यते च। अतः अप्रामाण्यस्य परतस्त्वं समागतम्। यदा न्यायमते तदेव अत्रापि दोषः एव अप्रामाण्य उत्पादकसामग्री इति यदा भाटैः मुरारिमिश्रीयैश्च स्वीकृतम्। अप्रामाण्य ग्राहकसामग्री तु भाटमते मिश्रमते च अनुमानादिकमेव। एवञ्च ज्ञानगतस्य अप्रामाण्यस्य उत्पादकसामग्री ग्राहकसामग्री च प्रामाण्य उत्पादकग्राहकसामग्रीतः भिन्नाः इति परतस्त्वं सिद्धम् अप्रामाण्यस्य उत्पत्तौ ज्ञप्तौ च तेषाम्। यद्यपि प्रामाण्यविषये तेषां स्वतस्त्वं वर्तते, अप्रामाण्यविषये तु परतस्त्वमेव वर्तते। धन्यवादः। नमस्कारः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्।